नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य 8पंचाशदधिकशततमे उपस्थितानां सर्वेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे ज्वल ह्वल मल नमा मनुपसर्गाद्वा इति गणसूत्र व्याख्यानावसरे कथं तर्हि प्रज्वालयति उन्नामयति इति घयन्तात् तत्करोति इति णौ इति पंक्तिः व्याख्याता। मन्ये भवद्भिः सर्वैरपि पंक्तेः अर्थः अवगतः स्यात्। अवगम्यते? अत्र तु काचन शंका नास्ति। प्रज्वालयति उन्नामयति इत्यत्र प्र इति उपसर्गपूर्वकस्य ज्वलधातोः उद इति उपसर्गपूर्वकस्य नमधातोः नित्वं मित्वं भवितुम् अर्हति। विकल्पेन तु निरुपसर्गस्य भवति, सोपसर्गस्य नित्यं भवति। तर्हि नित्यं मित्वे सति मितां ह्रस्वः इति ह्रस्वेनैव भवितव्यं। कीदृशं रूपं स्यात्? प्रज्वलयति उन्नामयति इति। किन्तु दृश्यते श्रूयते च प्रज्वालयति इति प्रयोगः, उन्नामयति इति प्रयोगः। स प्रयोगः कथम् उपपद्यते इति प्रश्नः आसीत्। तस्य प्रश्नस्य समाधानं कृतं घयन्तात् तत्करोति इति णौ एते रूपे भवता। अर्थात अत्र साक्षात् प्र इत्युपसर्गपूर्वकात् ज्वलधातोः णिच नास्ति, प्रेरणायां णिच नास्ति, अपितु अस्य प्रक्रिया भिन्ना वर्तते। का सा प्रक्रिया? प्रज्वलनं प्रज्वालः, उन्नमनं उन्नामः। अत्र भावे अर्थे प्र इत्युपसर्गपूर्वकात् ज्वलधातोः उद इत्युपसर्गपूर्वकात् नम धातोश्च घञ् प्रत्ययः अस्ति। घञ् प्रत्यये घञोयित्वात् उपधायाः अकारस्य अत उपधाया इति वृद्धौ प्रज्वाल उन्नाम इति रूपं भवति। तस्मात् घयन्तात् प्रज्वालं करोति उन्नामं करोति इत्यस्मिन् अर्थे तत् करोति तदा चष्टे इति गणसूत्रेण भवति धात्वर्थे णिच् प्रत्ययः। अयं णिच् प्रत्ययः धात्वर्थे अस्ति, प्रेरणायां नास्ति। धात्वर्थे णिचि तस्मिन् परे प्रज्वाल उन्नाम इति प्रातिपदिकस्य अकारस्य अन्त्यस्य लोपे प्रज्वाली उन्नामि इति ण्यन्तात् धातोः लटि प्रज्वालयति उन्नामयति इति रूपं सिद्ध्यति। अत्र तु ह्रस्वः ह्रस्वादेशः न प्रसजति। तस्मात् कारणात् अकारस्य यः लोपः संजातः टिलोपः, तस्य अल्लोपस्य अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवत्वेन स्थानिबद्भावेन अन्त्यः कः? अकारः। तस्मात् पूर्ववर्ती कः? लकारः। स उपधाभूतः। उन्नाम शब्दे मकारः उपधाभूतः। तस्य कथं ह्रस्वादेशो भवेत्? यस्य ह्रस्वादेशः कर्तुं इष्यते कस्य? आकारस्य। स आकारस्तु उपधा नास्ति, अतः ह्रस्वस्य प्रसंगोऽत्र न भवति। अतः प्रज्वालयति उन्नामयति इति रूपे सिद्ध्यतः।
तथैव अग्रे प्रश्नान्तरम् अस्ति कथं संक्रामयतीति। भवतु प्रज्वालयतीति रूपं प्रक्रियान्तरेण साधितम्, उन्नामयति इति रूपं साधितं, परन्तु संक्रामयति इति रूपं कथं साधयितुं शक्यते? अत्रापि सैव प्रक्रिया इति वक्तुं नेष्यते, न शक्यते वक्तुं। कुतः? यतः अत्र संपूर्वकात् क्रमधातोः भावे अर्थे संक्रमणे अर्थे घञ नास्ति। घञ तु भवितुम् अर्हति, घञ कृते संक्राम शब्दः साधयितुं शक्यते, परन्तु तस्मात् संक्राम शब्दात् णौ विरम्यतां किञ्चित् अस्वास्थ्यं क्षम्यतां, मध्ये स्वास्थ्यकारणात् अनिवार्यतया विरामः सञ्जातः कश्चन। तो प्रश्नः अस्ति कथं संक्रामयति इति। यथा कथं प्रज्वालयति कथम उन्नामयति इति प्रश्नस्य उत्तरं दत्तं घयन्तात् तत् करोति इति णौ इति, तदुत्तरम् अस्य प्रश्नस्य भवितुं नार्हति। कुतः? यतो हि भावे अर्थे सम इत्युपसर्गपूर्वकात् क्रमधातोः घञ् प्रत्यये कृतेपि घञोयित्वात् क्रमः अकारस्य उपधायाः वृद्धिर्न भवति। कुतः? यतो हि प्राप्तायाः वृद्धेर्निषेधः अस्ति। नोदात्तोपदेशस्य मान्तस्य नाचमे। आङ् पूर्वक चम धातु भिन्नः यः उदात्तोपदेशः मान्तः तस्य उपधायाः वृद्धिर् ङीत लक्षणा न भवति। तो क्रमधातुः उदात्तोपदेशः अस्ति, मान्तः अस्ति, आङ् पूर्वक चम भिन्नः अस्ति, अतः अस्य उपधायाः आकारस्य वृद्धेर्निषेधः सञ्जातः। तेन घयन्तोपि संक्रम शब्द एव, न तु संक्रामः इति। तस्मात् घयन्तात् अपि संक्रम शब्दात् तत् करोति तदा चष्टे इति णिचि अल्लोपे केन रूपेण भवितव्यं? संक्रमि इति धातोः संक्रमयति इति प्रयोगेण भवितव्यं, न तु संक्रामयति इति प्रयोगेण। प्रश्नः अवगतः? कथं संक्रामयति इति अस्य प्रश्नस्य यः आशयः सः बुद्धौ प्रतिष्ठितः। पूर्वप्रश्नस्य उत्तरवत् अस्य प्रश्नस्य उत्तरं नास्ति, यतो हि अत्र उपधायाः वृद्धेर्निषेधः अस्ति। तस्मात् संक्रम शब्दात् णौ संक्रमि धातोः संक्रमयति इति प्रयोगः स्यात्, न तु संक्रामयति इति। अस्य प्रश्नस्य प्रकारान्तरेण उत्तरं दीयते। किं? मितां ह्रस्वः इति सूत्रे वा चित्तविरागे इत्यतो वा इत्यनुवर्त्य व्यवस्थित विभाषाश्रयणात् इति वृत्तिकृत्। अत्र संक्रामयति इत्यत्र घयन्तात् धात्वर्थे णिच न विधातव्यः, अपितु अत्र क्रमधातोः एव धातुपाठे पठितात् प्रेरणायाम् एव णिच प्रत्ययः अस्ति सम इत्युपसर्गपूर्वकात्। क्रमधातोः णिचि प्रत्यये
णिचः णित्वात् क्रमः अकारस्य उपधाभूतस्य वृद्धौ किं रूपं जातं संक्रामयि। अत्र मितां ह्रस्वः इति सूत्रेण मित्वात् ह्रस्वेन भवितव्यं। क्रमधातुः अमन्तः अस्ति। जनि जरीश क्नसु रंजो मन्ताश्च इति गणसूत्रेण अमन्तत्वात् मित्वं भवति। मित्वात् मितां ह्रस्वः इति ह्रस्वेन भवितव्यम्। अतः भवतां प्रश्नः संक्रामयति इति प्रयोगेण भाव्यं। कथं संक्रामयति इति प्रयोगः इति, परन्तु अस्य प्रश्नस्य उत्तरम् इदम् अस्ति यत् मितां ह्रस्वः इति सूत्रेण ह्रस्वादेशो यो विधीयते स ह्रस्वादेशः व्यवस्थित विभाषया भवति। तत्र तु वा शब्दो नोल्लिखितः, तर्हि कथं विभाषया भवति? यतत्र उच्यते वा चित्त गिरविरागे इत्यतो वा इत्यनुवर्त्य। पूर्वं सूत्रमस्ति वा चित्त विरागे, तस्मात् सूत्रात् वा इति पदं मितां ह्रस्वः इति सूत्रे अनुवर्त्यते। अतः मितां ह्रस्वः इति सूत्रेण ह्रस्वादेशो विभाषा भवति। यदि विभाषा भवति तर्हि तु सर्वत्रैव द्वैरूप्यं स्यात्, सर्वत्र रूपद्वयं स्यात्। ह्रस्वादेश पक्षे एकं, ह्रस्वादेशाभावे द्वितीयं। यथा ह्रस्वादेशे घटयति ह्रस्वादेशाभावे घाटयति इति स्यात्, परन्तु घाटयति इति प्रयोगस्तु न भवति। गमयति इति प्रयोगो भवति, गामयति इति प्रयोगस्तु न भवति। तर्हि कथम उच्यते वा इत्यनुवर्त्य विभाषा श्रयणं क्रियते इति? तत्र उक्तं विभाषा भवति, किन्तु सा विभाषा व्यवस्थिता वर्तते। व्यवस्थित विभाषा इयं। व्यवस्थित विभाषायाः अर्थः कः? यत्र नित्यं ह्रस्वादेशः इष्टः तत्र नित्यं भवति। यत्र ह्रस्वादेशो नेष्टः तत्र ह्रस्वादेशो नैव भवति, विकल्पेनापि न भवति। व्यवस्थित विभाषायाः अयम् आशयः। इष्टस्थले नित्यं ह्रस्वः, अनिष्टस्थले नित्यं ह्रस्वा भाव एव। न तु सर्वत्र सर्वेषु प्रयोगेषु ह्रस्वादेश विकल्पो भवति इति मन्तव्यम्। अतः गमयति, नमयति इत्यादिषु प्रयोगेषु, घटयति इत्यादिषु प्रयोगेषु नित्यमेव मित्वं भवति, किन्तु संक्रामयति इत्येतादृशेषु प्रयोगेषु व्यवस्थित विभाषया ह्रस्वादेशो नैव भवति। अतः संक्रामयति इति रूपं सिद्ध्यति। अस्याः पंक्तेः अर्थः मितां ह्रस्वः इति सूत्रे वा चित्त विरागे इत्यतो वा इत्यनुवर्त्य। वा इति पदम् अनुवर्तते मितां ह्रस्वः इति सूत्रे, तेन व्यवस्थित विभाषाश्रयणात्। मितां ह्रस्वः इत्यनेन व्यवस्थित विभाषया ह्रस्वादेशो भवति। अतः इष्टस्थले नित्यं मित्वम्, इष्टस्थलाभावे नित्यं ह्रस्वाभावः इति वृत्तिकृत व्याचख्यौ वृत्तिकारः एवं व्याख्यां विहितवान्। एतेन अनेनैव व्याख्यानेन रजो विश्रामयन् राज्ञाम्, अस्मिन् प्रयोगे विश्रामयन् इति पदस्यापि सिद्धिः कर्तुं शक्यते। धुर्यान् विश्रामयेति सः धुर्यान् विश्रामय इति। विश्रामय लोटी लकारे मध्यम पुरुषैक वचने प्रयोगो वर्तते। एते प्रयोगाः अपि, एतादृशाः अन्ये प्रयोगाः अपि विश्रामयन् इति लटः शत्रादेशे शत्रन्तस्य पुल्लिंगे प्रथमैकवचने रूपं वर्तते। लटि लकारे विश्रामयति, लटः स्थाने शत्रादेशे पुल्लिंगे प्रथमैकवचने विश्रामयन् इति प्रयोगः अस्ति। अत्र अभिपूर्वकः श्रमधातुः अस्ति। उभयोः प्रयोगयोः श्रमधातुः अमन्तः वर्तते,
अमन्तत्वात् जनि ज्रीश कृसुरंजो मन्ताश्च इत्यनेन नित्यं मित्वं भवति। मित्वात् मितां ह्रस्वः इत्यनेन आकारस्य उपधाभूतस्य ह्रस्वेन भवितव्यं। तेन कीदृशः प्रयोगः स्यात्? विश्रमयन् इति प्रयोगः स्यात्। विश्रमय इति प्रयोगः स्यात्, किन्तु प्रयोगः अस्ति विश्रामयन्। विश्रामय तो सप्रयोगः कथं? अस्य प्रयोगस्यापि समाधानम् इदमेव। किं? मितां ह्रस्वः इत्यनेन व्यवस्थित विभाषया ह्रस्वादेशो भवति। यत्र ह्रस्वादेशो नेष्टः तत्र ह्रस्वादेशो नैव भवति। इष्टस्थलेषु नित्यं ह्रस्वो भवति। यथा संक्रामयति इत्यत्र ह्रस्वो न भवति, तथैव विश्रामयन् इत्यत्रापि विश्रामय इत्यत्रापि ह्रस्वादेशो नैव भवति। इत्यादयः प्रयोगाः अपि व्याख्याताः इत्यादि व्याख्यातः। स्पष्टतया अवगतः अस्याः पंक्तेः अर्थः। अतः अग्रे सरणीयम्। अग्रे गणसूत्रम् अस्ति ग्लास्नावनुवमां च। अत्र पूर्वगणसूत्रात् पदद्वयम् अनुवर्तनीयम्। अनुपसर्गात् इति एकं, वा इति द्वितीयं। द्वे अपि पदे अनुवर्तनीये। तेन अस्य गणसूत्रस्य अर्थो भवति अनुपसर्गात् येषां मित्वं वा स्यात्। निरुपसर्गकाः ये एते धातवः ग्ला धातुः, स्ना धातुः, वनु धातुः, वम धातुश्च। एते ये धातवः निरुपसर्गाः सन्ति, तेषां धातूनां किं भवति? मित्वं विकल्पेन भवति। इयं विभाषा प्राप्ता प्राप्त विभाषा वर्तते। यतो हि अत्र ग्ला स्न अनयोः धात्वोः मित्वं प्राप्तं नास्ति। घटादिषु पाठाभावात् अनयोः धात्वोः मित्वं न प्राप्तम्। अन्येनापि गणसूत्रेण न प्राप्तम्। किंच वनु वम अनयोः नित्यं प्राप्तम्। वनु च नोच्यते इति पूर्वं पठितमस्ति घटादि प्रकरणे। वनु धातोः घटादित्वात् मित्वं प्राप्तम् अस्ति, घटादयो मितः इति गणसूत्रेण। वम धातोस्तु वम धातुः अमन्तः अस्ति, अतः जनि ज्रीश क्नसुरंजो मन्ताश्च इत्यनेन वम धातोरपि मित्वं प्राप्तम् अस्ति। वनु वम विषये नित्यं मित्वं प्राप्तम्, अतः प्राप्त विभाषा। ग्लास्ना विषये मित्वम् अप्राप्तम्, अतः अप्राप्त विभाषा। तेन गणसूत्रेण अनेन प्राप्ता प्राप्त विभाषा रूपेण कार्यं विधीयते। किं भवति? निरुपसर्गौ यौ ग्ला स्ना इति धातु तौ यदि निरुपसर्गौ उपसर्गरहितौ भवतः तदा तयोः विकल्पेन मित्वं भवति। सोपसर्गस्य तु न भवति, प्राप्तिरेव नास्ति। वनु वम एतौ धातु यदि निरुपसर्गौ भवतः तदा विकल्पेन मित्वं भवति। यदि तु वनु वमु एतौ धातु सोपसर्गौ भवतः तदा तयोः मित्वं नित्यं भवति। नित्यं भवति, नित्यं प्राप्तम् अस्ति नो, तो नित्यं प्राप्तं बाधित्वा अनेन निरुपसर्गात् विकल्पेन विधीयते। तो यदि वनु वम एतौ धातु अनुपसर्गौ स्तः तर्हि तु विकल्पेन भवति। यदि सोपसर्गौ भवतः तर्हि नित्यं भवति। अनुपसर्गात् येषां मित्वं वा स्यात्। आद्ययोः अप्राप्ते तदेव लिखितम्। आद्ययोः ग्लास्ना विषये अप्राप्ते मित्वे विकल्पारम्भः। इतरयोः अर्थात् वनु वम विषये प्राप्ते नित्यं प्राप्ते मित्वे
विभाषा विकल्पेन विधानम। तेन उदाहरणं किं भविष्यति? ग्ला धातोः निरुपसर्गस्य ग्लपयति मित्तुपक्षे ह्रस्वादेशे कृते मित्वाभावे ग्लापयति इत्यपि। एवं स्ना धातोः स्नपयति स्नापयति। वनु धातोः निरुपसर्गस्य वनयति वानयति। वम धातोः वमयति वामयति। असोपसर्गस्य तु ग्ला धातोः विग्लापयति अत्र न मित्वम्। सुस्नापयति अत्र न मित्वं न ह्रस्वः। वनु धातोः प्रवनयति तत्र उदाहरणं दत्तमासीत्। वनु च नोच्यते इत्यत्र उदाहरणे प्रवनयति इति प्रयोगः दत्तः आसीत्। तत्र उक्तं यत् निरुपसर्गस्य विकल्पे न वक्ष्यते, अतः सोपसर्गस्य इदम् उदाहरणम् अत्र दत्तमस्ति। प्रपूर्वकस्य वनु धातोः प्रवनयति इति एकमेव रूपम्। एवं प्रपूर्वकस्य वम धातोः प्रवमयति इति एकमेव रूपम्। ग्ला धातोः अणौ आदन्तत्वात् पुकी आकारस्य ग्लास्ना वनुममाम इत्यनेन मित्वात् ह्रस्वादेशे यः ग्लपयति इति प्रयोगः भवति तस्य सुन्दरः प्रयोगः अस्ति कालिदासकाव्ये अभिज्ञानशाकुन्तले। स्मर्यते पद्यं यही तपति तनुगात्रि मदनस्त्वा मनिषं मां पुनर्दहत्येव। अग्रे अस्ति ग्लपयति यथा शशांकं न तथा हि कुमुद्वतीं दिवसा। दिवसः यथा शशांकं ग्लपयति तथा कुमुद्वतीं न ग्लपयति। दिवसे किं भवति? चंद्रमाः नितरां धूसरो भवति। शशी दिवस धूसरो नीतिशतकस्य पद्यमस्ति। म्लानः भवति, कान्तिः तस्य नष्टप्राया भवति। यथा दिवसः शशांकं चंद्रमसं ग्लपयति क्षीण तेजसं करोति तथा कुमुदवतीं कमलिनीं सर्वथा नैव ग्लपयति। ग्लपयति यथा शशांकं न तथा हि कुमुदवतीं दिवसः। शोभनः प्रयोगः ग्लपयति इति साधितस्य पदस्य। एवं प्रकारेण अस्य गणसूत्रस्यापि अर्थः संजातः, उदाहरणानि अपि प्रदत्तानि। भवतु। अत्रैव विरामः क्रियते। ओम शांति शांति शांति।